ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्ति। विश्वं दर्पणदृश्यमाननगरे तुल्यन्निजान्तर्गतम् पश्यन्नात्मनि मायया बहिर्भूतं यथा निद्रया यः साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयम् तस्मै श्रीगुरुमूर्तये नमः। इदं श्रीदक्षिणामूर्तये। वागीशायस्य वक्षसि यस्य च वक्षसि यस्यास्ति हृदये संवित् तं नृसिंहमहं भजे। ॐ नमः परमहंसास्वादित चरणकमलचिन्मकरन्दाय भक्तजनमानसनिवासाय श्रीरामचन्द्राय विश्वसर्गविसर्गादि नवलक्षणलक्षितं श्रीकृष्णाख्यं परं धाम जगद्धाम नमामतं। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नमः। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातर आजुहाव पुत्रेति तन्मयतया तरवोऽभिनेदुः तं सर्वभूतहृदयं मुनिमानतोऽस्मि। संसारसागरे मग्नं दीनं मां करुणानिधे कर्ममोहगृहीताङ्गं मामुद्धर भवार्णवात्। श्रीमद्भागवताख्योऽयं प्रत्यक्षः कृष्ण एव हि स्वीकृतोऽसि मया नाथ मुक्त्यर्थं भवसागरे। मनोरथो मदीयोऽयं सफलः सर्वथा त्वया निर्विघ्नेनैव कर्तव्यः दासोऽहं तव केशव। शुकरूपप्रबोधज्ञ सर्वशास्त्रविशारद एतत्कथाप्रकाशेन मदज्ञानं विनाशय। जन्माद्यस्य यतोऽन्वयादितरतः चार्थेष्वभिज्ञस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। આપણે પ્રારંભ કરીએ પહેલાં એક સંકલ્પ કરીએ. આપણા દિલીપભાઈ અત્યારે હોસ્પિટલમાં છે અને સારા એવા બીમાર છે, એટલે આપણે ભગવાનને હૃદયથી પ્રાર્થના કરીએ કે એ જલ્દી સારા થઈ જાય, એમનું સ્વાસ્થ્ય બરાબર થઈ જાય. એ પ્રકારની પ્રાર્થના સાથે આપણે આજે અને રોજ એ પ્રકારના સંકલ્પથી પ્રાર્થના કરીશું.
તો ગઈકાલે કહ્યું તે પ્રમાણે હું બોલું એ પ્રકારે તમે દોહરાવજો, એવો પ્રયોગ કરી આપણે જોઈએ કેમ થાય છે, કેટલો સમય લાગે છે. अथ पुरुषोत्तम सहस्रनाम स्तोत्रम्. अथ श्री पुरुषोत्तम सहस्रनाम स्तोत्रम्. पुराण पुरुषो विष्णुः पुरुषोत्तम उच्यते. पुराण पुरुषो विष्णुः पुरुषोत्तम उच्यते. नाम्नां सहस्रं वक्ष्यामि तस्य भागवतोद्धृतम्. सहस्रं वक्ष्यामि तस्य भागवतोद्धृतम्. यस्य प्रसादाद् वागीशाः प्रजेशा विभवोन्नताः. यस्य प्रसादाद् वागीशाः प्रजेशा विभवोन्नताः. क्षुद्रा अपि भवत्याशु श्रीकृष्णं तन्नतोऽस्म्यहम्. क्षुद्रा अपि भवन्त्याशु श्रीकृष्णं तन्नतोऽस्म्यहम्. अनन्ता एव कृष्णस्य लीलानामप्रवर्तिकाः. अनन्ता एव कृष्णस्य लीलानामप्रवर्तिकाः. उक्ता भागवते गूढाः प्रकटा अपि कुत्रचित्. उक्ता भागवते गूढा प्रकटा इति कुत्रचित्. अतस्तानि प्रवक्ष्यामि नामानि मुरवैरिणः. अतस्तानि प्रवक्ष्यामि नामानि मुरवैरिणः. सहस्रं यैस्तु पठितैः पठितं स्याच्छुकामृतम्. सहस्रं यैस्तु पठितैः पठितं स्याच्छुकामृतम्. कृष्णनाम सहस्रस्य ऋषिरग्निर्निरूपितः. कृष्णनाम सहस्रस्य ऋषिरग्निर्निरूपितः. गायत्री च तथा छन्दो देवता पुरुषोत्तमः. गायत्री च तथा छन्दो देवता पुरुषोत्तमः. विनियोगः समस्तेषु पुरुषार्थेषु वैमतः. विनियोगः समस्तेषु पुरुषार्थेषु वैमतः. बीजं भक्तप्रियः शक्तिः सत्यवागुच्यते हरिः. बीजं भक्तप्रियः शक्तिः सत्यवागुच्यते हरिः. भक्तोद्धरणयत्नस्तु मन्त्रोऽत्र परमो मतः. भक्तोद्धरणयत्नस्तु मन्त्रोऽत्र परमो मतः. अवतारितभक्तांशः कीलकं परिकीर्तितम्. अवतारितभक्तांशः कीलकं परिकीर्तितम्. अस्त्रं सर्वसमर्थश्च गोविन्दः कवचं मतम्. अस्त्रं सर्वसमर्थश्च गोविन्दः कवचं मतम्. पुरुषो ध्यानमत्रोक्तं सिद्धिशरणसंस्मृतिः. पुरुषो ध्यानमत्रोक्तः सिद्धिशरणसंस्मृतिः. अथ सहस्रनामस्तोत्रम्. सहस्रनामस्तोत्रम्. श्रीकृष्णस्य सच्चिदानन्दो नित्यलीलाविनोदकृत. श्रीकृष्ण सच्चिदानन्दो नित्यलीला विनोदकृत. सर्वागमविनोदी च लक्ष्मीशः पुरुषोत्तमः. सर्वागमविनोदी च लक्ष्मीशः पुरुषोत्तमः. आदिकालः सर्वकालः कालात्मा माययावृतः. आदिकालः सर्वकालः कालात्मा माययावृतः. भक्तोद्धारप्रयत्नात्मा जगत्कर्ता जगन्मयः. भक्तोद्धारप्रयत्नात्मा जगत्कर्ता जगन्मयः. रजः प्रवर्तको ब्रह्मा मरीच्यादिपितामहः. नामलीलापरो विष्णुर्व्यासात्मा शुकमोक्षदः. नामलीलापरो विष्णुर्व्यासात्मा शुकमोक्षदः. व्यापवैकुण्ठदाता च श्रीमद्भागवतागमः. व्यापि वैकुण्ठदाता च श्रीमद्भागवतागमः. शुकवागमृताब्धीन्दुःशौनकाद्यखिलेष्टदः. भक्तिप्रवर्तकस्त्राता व्यासचिन्ता विनाशकः.
सर्वसिद्धान्तवागात्मा नारदाद्यखिलेष्टदः सर्वसिद्धान्तवागात्मा नारदादखिलेष्टदः अन्तरात्मा ध्यानगम्यो भक्तिरत्नप्रदायकः अन्तरात्मा ध्यानगम्यो भक्तिरत्नप्रदायकः मुक्तोपसृप्य पूर्णात्मा मुक्तानां रतिवर्धनः मुक्तोपसृप्य पूर्णात्मा मुक्तानां रतिवर्धनः भक्तकार्यैकनिरतो द्रौण्यस्त्रविनिवारकः भक्तकार्यैकनिरतो द्रौण्यस्त्रविनिवारकः भक्तस्मयप्रणेता च भक्तवाक्परिपालकः भक्तस्मयप्रणेता च भक्तवाक्परिपालकः ब्रह्मण्यदेवो धर्मात्मा भक्तानां च परीक्षकः ब्रह्मण्यदेवो धर्मात्मा भक्तानां च परीक्षकः आसन्नहितकर्ता च मायाहितकरः प्रभुः आसन्नहितकर्ता च मायाहितकरः प्रभुः उत्तराप्राणदाता च ब्रह्मास्त्रविनिवारकः उत्तरा प्राणदाता च ब्रह्मास्त्रविनिवारकः सर्वतः पाण्डवपतिः परीक्षिच्छुद्धिकारणम् सर्वतः पाण्डवपतिः परीक्षिच्छुद्धिकारणम् गूढात्मा सर्ववेदेषु भक्तैकहृदयङ्गमः गूढात्मा सर्ववेदेषु भक्तैकहृदयङ्गमः कुन्तीस्तुत्यः प्रसन्नात्मा परमाद्भुतकार्यकृत कुन्तिस्तुत्यः प्रसन्नात्मा परमाद्भुतकार्यकृत भीष्ममुक्तिः प्रदस्वामी भक्तमोहनिवारकः भीष्ममुक्तिप्रदः स्वामी भक्तमोहनिवारकः सर्वावस्थासु संसेव्यः समः सुखहितप्रदः सर्वावस्थासु संसेव्यः समः सुखहितप्रदः कृतकृत्यः सर्वसाक्षी भक्तः श्रीरतिवर्धनः कृतकृत्यः सर्वसाक्षी भक्तः श्रीरतिवर्धनः सर्वसौभाग्यनिलयः परमाश्चर्यरूपधृक् सर्वसौभाग्यनिलयः परमाश्चर्यरूपधृक् अनन्यपुरुषः स्वामी द्वारकाभाग्यभाजनम् अनन्यपुरुषः स्वामी द्वारकाभाग्यभाजनम् बीजसंस्कारकर्ता च परीक्षिज्ञानपोषकः बीजसंस्कारकर्ता च परीक्षिज्ञानपोषकः सर्वत्र पूर्णगुणकः सर्वभूषणभूषितः सर्वत्र पूर्णगुणकः सर्वभूषणभूषितः सर्वलक्षणदाता च धृतराष्ट्रविमुक्तिदः सर्वलक्षणदाता च धृतराष्ट्रविमुक्तिदः सन्मार्गरक्षको नित्यं विदुरप्रीतिपूरकः सन्मार्गरक्षको नित्यं विदुरप्रीतिपूरकः लीलाव्यामोहकर्ता च कालधर्मप्रवर्तकः लीलाव्यामोहकर्ता च कालधर्मप्रवर्तकः पाण्डवानां मोक्षदाता परीक्षिद्भाग्यवर्धनः पाण्डवानां मोक्षदाता परीक्षिद्भाग्यवर्धनः कलिनिग्रहकर्ता च धर्मादीनां च पोषकः कलिनिग्रहकर्ता च धर्मादीनां च पोषकः सत्सङ्गज्ञानहेतुश्च सत्सङ्गज्ञानहेतुश्च श्रीभागवतकारणम् सत्सङ्गज्ञानहेतुश्च श्रीभागवतकारणम् प्राकृतादृष्टमार्गश्च श्रोतव्यः सकलागमैः प्राकृतादृष्टमार्गश्च श्रोतव्यः सकलागमैः कीर्तितव्यः शुद्धभावैः स्मर्तव्यश्चात्मवित्तमैः कीर्तितव्यः शुद्धभावैः स्मर्तव्यश्चात्मवित्तमैः अनेकमार्गकर्ता च नानाविधगतिप्रदः अनेकमार्गकर्ता च नानाविधगतिप्रदः पुरुषः सकलाधारः सत्त्वैकनिलयात्मभूः पुरुषः सकलाधारः सत्त्वैकनिलयात्मभूः
सर्वध्येयो योगगम्यो भक्तिग्राह्यस्वरप्रियः सर्वज्ञेयो योगगम्यो भक्त्याग्राह्यसुरप्रियः जन्मादिसार्थककृतिर्लीलाकर्ता पतिस्सताम् जन्मादिसार्थककृतिर्लीलाकर्ता पतिः सताम् आदिकर्ता सत्त्वकर्ता सर्वकर्ता विशारदः आदिकर्ता सत्त्वकर्ता सर्वकर्ता विशारदः नानावतारकर्ता च ब्रह्माविर्भावकारणम् नानावतारकर्ता च ब्रह्माविर्भावकारणम् दशलीलाविनोदी च नानासृष्टिप्रवर्तकः दशलीला विनोदी च नानासृष्टिप्रवर्तकः अनेककल्पकर्ता च सर्वदोषविवर्जितः अनेककल्पकर्ता च सर्वदोषविवर्जितः वैराग्यहेतुस्तीर्थात्मा सर्वतीर्थफलप्रदः वैराग्यहेतुस्तीर्थात्मा सर्वतीर्थफलप्रदः तीर्थशुद्धैकनिलयः स्वमार्गपरिपोषकः तीर्थशुद्धैकनिलयः स्वमार्गपरिपोषकः तीर्थकीर्तिर्भक्तगम्यो भक्तानुशयकार्यकृत तीर्थकीर्तिर्भक्तगम्यो भक्तानुशयकार्यकृत भक्ततुल्यः सर्वतुल्यः स्वेच्छा सर्वप्रवर्तकः भक्ततुल्यः सर्वतुल्यः स्वेच्छा सर्वप्रवर्तकः गुणातीतो नवद्यात्मा सर्गलीलाप्रवर्तकः गुणातीतो नवद्यात्मा सर्गलीलाप्रवर्तकः साक्षात् सर्वजगत्कर्ता महदादिप्रवर्तकः साक्षात् सर्वजगत्कर्ता महदादिप्रवर्तकः मायाप्रवर्तकः साक्षी मायारतिविवर्धनः मायाप्रवर्तकः साक्षी मायारतिविवर्धनः आकाशात्मा चतुर्मूर्तिश्चतुर्धा भूतभावनः आकाशात्मा चतुर्मूर्तिश्चतुर्धा भूतभावनः रजः प्रवर्तकौ ब्रह्मा मरीच्यादिपितामहः रजप्रवर्तको ब्रह्मा मरीच्यादिपितामहः वेदकर्ता यज्ञकर्ता सर्वकर्तामितात्मकः वेदकर्ता यज्ञकर्ता सर्वकर्तामितात्मकः अनेकसृष्टिकर्ता च दशधा सृष्टिकारकः अनेकसृष्टिकर्ता च दशधा सृष्टिकारकः यज्ञाङ्गो यज्ञवाराहो भूधरो भूमिपालकः यज्ञाङ्गो यज्ञवाराहो भूधरो भूमिपालकः सेतुर्विधर्णो जैत्रो हिरण्याक्षान्तकः सुरः सेतुर्विधरणो जैत्रो हिरण्याक्षान्तकः सुरः दितिकश्यपकामैकहेतुसृष्टिप्रवर्तकः इति कश्यपकामैकहेतुसृष्टिप्रवर्तकः देवाभयप्रदाता च वैकुण्ठाधिपतिर्महान् देवाभयप्रदाता च वैकुण्ठाधिपतिर्महान् सर्वगर्हप्रहारी सर्वगर्वप्रहारी च सनकाद्यखिलार्थदः सर्वगर्वप्रहारी च सनकाद्यखिलार्थदः सर्वाश्वासनकर्ता च भक्ततुल्याः वप्रदः सर्वाश्वासनकर्ता च भक्ततुल्याः वप्रदः काललक्षणहेतुश्च सर्वार्थज्ञापकः परः काललक्षणहेतुश्च सर्वार्थज्ञापकः परः भक्तोन्नतिकरः सर्वप्रकारसुखदायकः भक्तोन्नतिकरः सर्वप्रकारसुखदायकः नानायुद्धप्रहरणो ब्रह्मशापविमोचकः नानायुद्धप्रहरणो ब्रह्मशापविमोचकः पुष्टिसर्गप्रणेता च गुणसृष्टिप्रवर्तकः पुष्टिसर्गप्रणेता च गुणसृष्टिप्रवर्तकः कर्दमेष्टप्रदाता च देवहूत्यखिलार्थदः कर्दमेष्टप्रदाता च देवहूत्यखिलार्थदः शुक्लनारायणः सत्यः कालधर्मप्रवर्तकः शुक्लो नारायणः सत्यः
ज्ञानावतारः शान्तात्मा कपिलः कालनाशकः ज्ञानावतार शान्तात्मा कपिलः कालनाशकः त्रिगुणाधिपतिः साङ्ख्यशास्त्रकर्ता विशारदः त्रिगुणाधिपतिः साङ्ख्यशास्त्रकर्ता विशारदः सर्गदूषणहारी च पुष्टिमोक्षप्रवर्तकः सर्गदूषणहारी च पुष्टिमोक्षप्रवर्तकः लौकिकानन्ददाता च ब्रह्मानन्दप्रवर्तकः लौकिकानन्ददाता च ब्रह्मानन्दप्रवर्तकः भक्तिसिद्धान्तवक्ता च सगुणज्ञानदीपकः भक्तिसिद्धान्तवक्ता च सगुणज्ञानदीपकः आत्मप्रदः पूर्णकामो योगात्मा योगभावितः आत्मप्रदः पूर्णकामो योगात्मा योगभावितः जीवन्मुक्तिप्रदः जीवन्मुक्तिप्रदः एक વધારે લાગે जीवन्मुक्तिप्रदः श्रीमानन्यभक्ति એ જ કહું છું અમે નથી થયો એકદમ जीवन्मुक्तिप्रदः श्रीमानन्यभक्तिप्रवर्तकः जीवन्मुक्तिप्रदः श्रीमानन्यभक्तिप्रवर्तकः कालसामर्थ्यदाता च कालदोषनिवारकः कालसामर्थ्यदाता च कालदोषनिवारकः गर्भोत्तमज्ञानदाता कर्ममार्गनियायकः सर्वोत्तमज्ञानदाता मार्गनियामकः सर्वमार्गनिराकर्ता भक्तिमार्गैकपोषकः सर्वमार्गनिराकर्ता भक्तिमार्गैकपोषकः सिद्धिहेतुः सर्वहेतुः सर्वाश्चर्यैककारणम् सिद्धिहेतुः सर्वहेतुः सर्वाश्चर्यैककारणम् चेतना चेतनपतिः समुद्रपरिपूजितः चेतना चेतनपतिः समुद्रपरिपूजितः साङ्ख्याचार्यस्तुतः सिद्धपूजितः सर्वपूजितः साङ्ख्याचार्यस्तुतः सिद्धपूजितः सर्वपूजितः विसर्गकर्ता सर्वेशः कोटिसूर्यसमप्रभः विसर्गकर्ता सर्वेशः कोटिसूर्यसमप्रभः अनन्तगुणगम्भीरो महापुरुषपूजितः अनन्तगुणगम्भीरो महापुरुषपूजितः अनन्तसुखदाता च ब्रह्मकोटिप्रजापतिः अनन्तसुखदाता च ब्रह्मकोटिप्रजापतिः सुधाकोटिस्वास्थ्यहेतुः कामधुक्कोटिकामदः सुधाकोटिस्वास्थ्यहेतुः कामदुःखकोटिकामदः समुद्रकोटिगम्भीरस्तीर्थकोटिसमाह्वयः समुद्रकोटिगम्भीरस्तीर्थकोटिसमाह्वयः सुमेरुकोटिनिष्कम्पः कोटिब्रह्माण्डविग्रहः सुमेरुकोटिनिष्कम्पः कोटिब्रह्माण्डविग्रहः कोट्यश्वमेधपापघ्नो वायुकोटिमहाबलः कोट्यश्वमेधपापज्ञो वायुकोटिमहाबलः कोटिन्दुजगदानन्दी शिवकोटिप्रसादकृत कोटिनिजगदानन्दी शिवकोटिप्रसादकृत सर्वसद्गुणमाहात्म्यः सर्वसद्गुणभाजनम् सर्वसद्गुणमाहात्म्यः सर्वसद्गुणभाजनम् मन्वादिप्रेरको धर्मो यज्ञनारायणः परः मन्वादिप्रेरको धर्मो यज्ञनारायणः परः એ તો ખરું પણ હવે આકૂતિ સૂનુર્દેવેન્દ્રો રુચિજન્મા ભયપ્રદઃ आकुतिसुनुर्देवेन्द्रो रुचिजन्मा भयप्रदः એ શું દીર્ઘ છે
आकूति सूनुर्देवेन्द्रो रुचिजन्मा भयप्रदः आकूति सुनुर्देवेन्द्रो रुचिजन्मा भयप्रदः दक्षिणापतिरोजस्वी क्रियाशक्तिः परायणः दक्षिणापतिरोजस्वी क्रियाशक्तिः परायणः दत्तात्रेयो योगपति योगमार्गप्रवर्तकः दत्तात्रेयो योगपति योगमार्गप्रवर्तकः अनसूया गर्भरत्नमृषिवंशविवर्धनः अनसूया गर्भरत्नं ऋषिवंशविवर्धनः गुणत्रयविभागज्ञश्चतुर्वर्गविशारदः गुणत्रयविभागज्ञश्चतुर्वर्गविशारदः नारायणो धर्मसूनुर्मूर्तिपुण्ययशस्करः नारायणो धर्मसूनुर्मूर्तिपुण्ययशस्करः सहस्रकवचच्छेदी तपःसारो नरप्रियः सहस्रकवचच्छेदी तपःसारो नरप्रियः विश्वानन्दप्रदः कर्मसाक्षी भारतपूजितः विश्वानन्दप्रदः कर्मसाक्षी भारतपूजितः अनन्ताद्भुतमाहात्म्यो बदरीस्थानभूषणम् अनन्ताद्भुतमाहात्म्यो बदरीस्थानभूषणम् जितकामो जितक्रोधो जितसङ्गो जितेन्द्रियः जितकामो जितक्रोधो जितसङ्गो जितेन्द्रियः उर्वशी प्रभवः स्वर्गसुखदायी स्थितिप्रदः उर्वशी प्रभवः स्वर्गसुखदायी स्थितिप्रदः अमानी मानदो गोप्ता भगवः शास्त्रबोधकः मानी मानदो गोप्ता भगवच्छास्त्रबोधकः ब्रह्मादिवन्द्यो हंसश्रीर्माया वैभवकारणम् ब्रह्मादिवन्द्यो हंस श्रीमाया वैभवकारणम् विविधानन्तसर्गात्मा विश्वपूर्णतत्परः वेदानन्तसर्गात्मा विश्वपूरणतत्परः यज्ञजीवनहेतुश्च यज्ञस्वामीष्टबोधकः यज्ञजीवनहेतुश्च यज्ञस्वामीष्टबोधकः नानासिद्धान्तगम्यश्च सप्ततन्तुश्च षड्गुणः नानासिद्धान्तगम्यश्च सप्ततन्तुश्च षड्गुणः प्रतिसर्गजगत्कर्ता नानालीलाविशारदः प्रतिसर्गजगत्कर्ता नानालीलाविशारदः ध्रुवप्रियो ध्रुवस्वामी चिन्तिताधिकदायकः ध्रुवप्रियो ध्रुवस्वामी चिन्तिताधिकदायकः दुर्लभानन्तफलदो दयानिधिरमित्रः दुर्लभानन्तफलदो दयानिधिरमित्रः अङ्गस्वामी कृपासारो वैन्यो भूमिनियामकः अङ्गस्वामी कृपासारो वैन्यो भूमिनियामकः भूमिदोग्धा प्रजाप्राणपालनैकपरायणः भूमिदोग्धा प्रजा प्राणपालनैकपरायणः यशोदाता ज्ञानदाता सर्वधर्मप्रदर्शकः यशोदाता ज्ञानदाता सर्वधर्मप्रदर्शकः पुरञ्जनो जगन्मित्रं विसर्गान्तप्रदर्शकः पुरञ्जनो जगन्मित्रं विसर्गान्तप्रदर्शकः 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 प्रचेतसां पतिश्चित्रभक्तिहेतुर्जनार्दनः चेतसां पतिश्चित्रभक्तिहेतुर्जनार्दनः स्मृतिहेतुर्ब्रह्मभावसायुज्यादिप्रदः शिवः स्मृतिहेतुर्ब्रह्मभावसायुज्यादिप्रदः शुभः विजयी स्थितिलीलाब्धिरच्युतो विजयप्रदः विजयी स्थितिलीलाब्धिरच्युतो विजयप्रदः स्वसामर्थ्यप्रदो भक्तकीर्तिहेतुरधोक्षजः स्वसामर्थ्यप्रदो भक्तकीर्तिहेतुरधोक्षजः प्रियव्रतप्रियस्वामी स्वेच्छावादविशारदः प्रियव्रतप्रियस्वामी स्वेच्छावादविशारदः सङ्गगम्यस्वप्रकाशः सर्वसङ्गविवर्जितः सङ्गगम्य स्वप्
इच्छायां च समर्यादस्त्यागमात्रोपलम्भनः इच्छायां च समर्यादस्त्यागमात्रोपलम्भनः अचिन्त्यकार्यकर्ता च तर्कागोचरकार्यकृत अचिन्त्यकार्यकर्ता च तर्कागोचरकार्यकृत शृङ्गाररसमर्यादा आग्निध्ररसभाजनम् शृङ्गाररसमर्यादा आग्निध्ररसभाजनम् नाभीष्टपूरकः कर्ममर्यादा दर्शनोत्सुकः नाभीष्टपूरकः कर्ममर्यादा दर्शनोत्सुकः सर्वरूपोद्भुततमो मर्यादा पुरुषोत्तमः सर्वरूपोद्भुततमो मर्यादा पुरुषोत्तमः सर्वरूपेषु सत्यात्मा कालसाक्षी शशिप्रभः सर्वरूपेषु सत्यात्मा कालसाक्षी शशिप्रभः मेरुदेवी व्रतफलमृषभो भगलक्षणः मेरुदेवी व्रतफलवृषभो भगलक्षणः जगत्सन्तर्पको मेघरूपी देवेन्द्रदर्पः जगत्सन्तर्पको मेघरूपी देवेन्द्रदर्पः जयन्ती पतिरत्यन्तप्रमाणाशेषलौकिकः जयन्ती पतिरत्यन्तप्रमाणाशेषलौकिकः शतधान्यस्तभूतात्मा शतानन्दो गुणप्रसूः शतधान्यस्तभूतात्मा शतानन्दो गुणप्रसूः वैष्णवोत्पादनपरः सर्वधर्मोपदेशकः वैष्णवोत्पादनपरः सर्वधर्मोपदेशकः परहंसक्रियागोप्ता योगचार्या प्रदर्शकः परहंसक्रियागोप्ता योगचर्या प्रदर्शकः परहंसक्रिया गोप्ता योगचर्या प्रदर्शकः चतुर्थाश्रमनिर्णेता सदानन्दशरीरवान् चतुर्थाश्रमनिर्णेता सदानन्दशरीरवान् प्रदर्शितान्यधर्मश्च भरतस्वाम्यपारकृत प्रदर्शितान्यधर्मश्च भरतस्वाम्यपारकृत यथावत्कर्मकर्ता च सङ्गानिष्टप्रदर्शकः यथावत्कर्मकर्ता च सङ्गानिष्टप्रदर्शकः आवश्यकपुनर्जन्म कर्ममार्गप्रदर्शकः आवश्यकपुनर्जन्म कर्ममार्गप्रदर्शकः यज्ञरूपमृगशान्तः सहिष्णुः सत्पराक्रमः यज्ञरूपमृगशान्तः सहिष्णुः सत्यपराक्रमः रहुगणगतिज्ञश्च रहुगणविमोचकः रहुगणगतिज्ञश्च रहुगणविमोचकः भवाटवी तत्त्ववक्ता बहिर्मुखहिते रतः भवाटवी तत्त्ववक्ता बहिर्मुखहिते रतः गयस्वामी स्थानवंशकर्ता स्थानविभेदकृत गयस्वामी स्थानवंशकर्ता स्थानविभेदकृत पुरुषावयवो भूमिविशेषविनिरूपकः पुरुषावयवो भूमिविशेषविनिरूपकः जम्बुद्वीपपतिर्मेरुनाभिपद्मरुहाश्रयः जम्बुद्वीपमतिर्मेरुनाभिपद्मरुहाश्रयः नानाविभूतिलीलाढ्यो गङ्गोत्पत्तिनिदानकृत नानाविभूतिलीलाढ्यो गङ्गोत्पत्तिनिदानकृत गङ्गामाहात्म्यहेतुश्च गङ्गारूपोऽतिगूढकृत गङ्गामाहात्म्यहेतुश्च गङ्गारूपोऽतिगूढकृत वैकुण्ठदेहेत्वं बुज्जन्मकृत्सर्वपावनः वैकुण्ठदेहहेत्वं भुजन्मकृत्सर्वपावनः शिवस्वामी शिवोपास्यो गूढः सङ्कर्षणात्मकः शिवस्वामी शिवोपास्यो गूढः सङ्कर्षणात्मकः स्थानरक्षार्थमस्यादिरूपः सर्वैकपूजितः रक्षार्थमस्यादिरूपः सर्वैकपूजितः उपास्य नानारूपात्मा ज्योतिरूपो गतिप्रदः उपास्य नानारूपात्मा ज्योतिरूपो गतिप्रदः
सूर्यनारायणो वेदकान्तिरुज्ज्वलवेशधृक् सूर्यनारायणो वेदकान्तिरुज्ज्वलवेशधृक् हंसोऽन्तरिक्षगमनः सर्वप्रसवकारणम् हंसोऽन्तरिक्षगमनः सर्वप्रसवकारणम् आनन्दकर्ता वसुदो बुधो वाक् आनन्दकर्ता वसुदो बुधो वाक्पतिरुज्ज्वलः आनन्दकर्ता वसुदो बुधो वाक्पतिरुज्ज्वलः कालात्मा कालकालश्च कालच्छेदकृदुत्तमः कालात्मा कालकालश्च कालच्छेदकृदुत्तमः शिशुमारः सर्वमूर्तिराधिकैदेव स शिशुमारः सर्वमूर्तिराधिदैविकरूपधृक् शिशुमारः सर्वमूर्तिरादिदैविकरूपधृक् अनन्तसुखभोगाढ्यो विवरैश्चर्यभाजनम् अनन्तसुखभोगाढ्यो विवरैश्वर्यभाजनम् सङ्कर्षणो दैत्यपतिः सर्वाधारो बृहद्वपुः सङ्कर्षणो दैत्यपतिः सर्वाधारो बृहद्वपुः अनन्तनरकच्छेदि स्मृतिमात्रार्तिनाशनः अनन्तनरकश्चेदि स्मृतिमात्रार्तिनाशनः सर्वानुग्रहकर्ता च मर्यादाभिन्नशास्त्रकृत सर्वानुग्रहकर्ता च मर्यादा भिन्नशास्त्रकृत कालान्तकभयच्छेदी नाम सामर्थ्यरूपधृक् कालान्तकभयच्छेदी नाम सामर्थ्यरूपधृक् उद्धारानर्हगोप्त्रात्मा नामादिप्रेरकोत्तमः उद्धारानर्हगोप्तात्मा नामादिप्रेरकोत्तमः अजामिलमहादुष्टमोचको घविमोचकः अजामिलमहादुष्टमोचो मोचको विमोचकः धर्मवक्ता क्लिष्टवक्ता विष्णुधर्मस्वरूपधृक् धर्मवक्ता क्लिष्टवक्ता विष्णुधर्मस्वरूपधृक् सन्मार्गप्रेरको धर्ता त्यागहेतुरधोक्षजः सन्मार्गप्रेरको धर्ता त्यागहेतुरधोक्षजः वैकुण्ठपुरनेता च दाससमृद्धिकारकः वैकुण्ठपुरनीता च दाससमृद्धिकारकः दक्षप्रसादकृद्हंसगुह्यस्तुतिविभावनः दक्षप्रसादकृद्हंसगुह्यस्तुतिविभावनः स्वाभिप्रायप्रवक्ता च मुक्तजीवप्रसूतिकृत स्वाभिप्रायप्रवक्ता च मुक्तजीवप्रसूतिकृत नारदप्रेरणात्मा च हर्यश्वब्रह्मभावनः नारदप्रेरणात्मा च हर्यश्वब्रह्मभावनः शबलाश्वहितो गूढवाक्यार्थज्ञापनक्षमः शबलाश्वहितो गूढवाक्यार्थज्ञापनक्षमः गूढार्थज्ञापकः स्वरमोक्षानन्दप्रतिष्ठितः गूढार्थज्ञापकः सर्वमोक्षानन्दप्रतिष्ठितः पुष्टिप्ररोहहेतुश्च दासैकज्ञातहृद्गतः पुष्टिप्ररोहहेतुश्च दासैकज्ञानगतः शान्तिकर्ता सुहितकृत् शान्तिकर्ता सुहितकृत्स्त्रीप्रसुः सर्वकामधुक् शान्तिकर्ता सुहितकृत् श्रीवसुः सर्वकामदुःख पुष्टिवंशप्रणेता च विश्वरूपेष्टदेवता पुष्टिवंशप्रणेता च विश्वरूपेष्टदेवता कवचात्मा पालनात्मा वर्मोपचितिकारणम् कवचात्मा पालनात्मा वर्मोपचितिकारणम् विश्वरूपशिरश्छेदी त्वाष्टयज्ञविनाशकः विश्वरूपशिरश्छेदी राष्ट्रयज्ञविनाशकः वृत्रस्वामी वृत्रगम्यो वृत्तव्रतपरायणः वृत्रस्वामी वृत्रगम्यो वृत्रव्रतपरायणः वृत्रकीर्तिर्वृत्तमोक्षो मघवत्प्राणरक्षकः वृत्रकीर्तिर्वृत्रमोक्षो मघवत्प्राणरक्षकः
अश्वमेध हविर्भोक्ता देवेन्द्रामिव नाशकः अश्वमेधहविर्भोक्ता देवेन्द्राभिमनाशकः संसारमोचकश्चित्रकेतुबोधनतत्परः संसारमोचकश्चित्रकेतुबोधनतत्परः मन्त्रसिद्धिस्सिद्धिहेतुः सुसिद्धिफलदायकः मन्त्रसिद्धिस्सिद्धिहेतुः सुसिद्धिफलदायकः महादेवतिरस्कर्ता भक्तपूर्वार्थनाशकः महादेवतिरस्कर्ता भक्तिपूर्वार्थनाशकः देवब्राह्मणविद्वेषवैमुख्यज्ञापकः शिवः देवब्राह्मणविद्वेषवैमुख्यज्ञापकः शिवः आदित्यो दैत्यराजश्च मरुत्पतिरचिन्त्यकृत आदित्यो दैत्यराजश्च मरुत्पतिरचिन्त्यकृत मरुतां भेदकस्त्राता व्रतात्मा व्रतात्मा पुंप्रसूतिकृत मरुतां भेदकस्त्राता व्रतात्मा पुंप्रसूतिकृत कर्मात्मा वासनात्मा च ऊतिलीलापरायणः कर्मात्मा वासनात्मा च ऊतिलीलापरायणः समदैत्यसुरस्वात्मा वैषम्यज्ञानसंशयः समदैत्यसुरस्वात्मा वैषम्यज्ञानसंश्रयः देहाद्युपाधिरहितः सर्वज्ञः सर्वहेतुवित् देवाद्युपाधिरहितः सर्वज्ञः सर्वहेतुवित् ब्रह्मवाक्स्थापनपरः स्वजन्मावधिकार्यकृत ब्रह्मवाक्स्थापनपरस्वजन्मावधिकार्यकृत सदसद्वासनाहेतुस्त्रिसन्ध्यो भक्तमोचकः त्रिसत्यो भक्तमोचकः सदसद्वासना हेतुस्त्रिसत्यो भक्त भक्तमोचकः हिरण्यकशिपुद्वेषी प्रविष्टात्मातिभीषणः हिरण्यकशिपुद्वेषी प्रविष्टात्मातिभीषणः शान्तिज्ञानादिहेतुश्च प्रह्लादोत्पत्तिकारणम् शान्तिज्ञानादिहेतुश्च प्रह्लादोत्पत्तिकारणम् दैत्यसिद्धान्तसद्वक्ता तपःसार उदारधीः दैत्यसिद्धान्तसद्वक्ता तपःसार उदारधीः दैत्यहेतुप्रकटनो भक्तिचिह्नप्रकाशकः दैत्यहेतुप्रकटनो भक्तिचिह्नप्रकाशकः सद्वेषहेतुः सद्वेषवासनात्मा निरन्तरः सद्वेषहेतुः सद्वेषवासनात्मा निरन्तरः नैष्ठुर्यसीमा प्रह्लादवत्सलः सङ्गदोषः नैष्ठुर्यसीमा प्रह्लादवत्सलः सङ्गदोषः महानुभावः साकारः सर्वाकारः प्रमाणभूः महानुभावः साकारः सर्वाकारः प्रमाणभूः स्तम्भप्रसूतिर्नरहरिर्नृसिंहो भीमविक्रमः स्तम्भप्रसूतिर्नृहरिनृसिंहो भीमविक्रमः विकटाश्चोललज्जिह्वो नखशस्त्रो जीवोत्कटः विकटास्यो ललञ्जिह्वो नखशस्त्रो जगोत्कटः हिरण्यकशिपुच्छेदी क्रूरदैत्यविनाशकः हिरण्यकशिपुच्छेदी क्रूरदैत्यनिवारकः सिंहासनस्थः क्रोधात्मा लक्ष्मीभयविवर्धनः सिंहासनस्थः क्रोधात्मा लक्ष्मीभयविवर्धनः ब्रह्माद्यन्तभयभूरपूर्वाचिन्त्यरूपधृक ब्रह्माद्यन्तभयभूरपूर्वाचिन्त्य नित्यरूपधृक भक्त्यैकशान्तहृदयो भक्तस्तुत्यस्तुतिप्रियः भक्तैकशान्तहृदयो भक्तस्तुत्यस्तुतिप्रियः भक्ताङ्गलेहनोद्धूतक्रोधपुञ्जप्रशान्तधीः भक्ताङ्गलेहनोद्धृतक्रोधपुञ्जप्रशान्तधीः श्रुतिमात्रभयत्राता ब्रह्मबुद्धिप्रदायकः स्मृतिमात्रभयत्राता ब्रह्मबुद्धिप्रदायकः
गोरूपधार्यमृतपाः शिवकीर्तिविवर्धनः गोरूपधार्यमृतपा शिवकीर्तिविवर्धनः धर्मात्मा सर्वकर्मात्मा विशेषात्माश्रयप्रभुः धर्मात्मा सर्वकर्मात्मा विशेषात्मा श्रमप्रभुः श्रयप्रभु के श्रम से श्रम से हाँ, श्रम। विशेषात्म श्रम प्रभु चेक संसारमग्नस्वोद्धरता सन्मार्गाखिल तत्त्ववाग संसारमग्नसोद्धरता सन्मार्गाखिल तत्त्ववान् आचारात्मा सदाचारो मन्वन्तरविभावनः आचारात्मा सदाचारो मन्वन्तरविभावनः स्मृत्याशेषाशुभहरो गजेन्द्रस्मृतिकारणम् स्मृत्याशेषाशुभहरो गजेन्द्रस्मृतिकारणम् जातिस्मरणहेत्वेकपूजा भक्तिस्वरूपदः जातिस्मरणहेत्वैकपूजा भक्तिस्वरूपदः यज्ञो भयान्मनुत्राता विभुर्ब्रह्मव्रताश्रयः यज्ञो भयान्मनुत्राता विभुर्ब्रह्मव्रताश्रयः सत्यसेनो दुष्टघाती हरिर्गजविमोचकः सत्यसेनो दुष्टघाती हरिर्गजविमोचकः वैकुण्ठो लोककर्ता च अजितोऽमृतकारणम् वैकुण्ठो लोककर्ता च अजितोऽमृतकारणम् उरुक्रमो भूमिहर्ता सार्वभौमो बलिप्रियः गुरुक्रमो भूमिहर्ता सार्वभौमो बलिप्रियः विभुः सर्वहितैकात्मा विश्वक्सेनः शिवप्रियः विभुः सर्वहितैकात्मा विश्वक्सेन शिवप्रियः धर्मसेतुर्लोकधृतिः सुधर्मान्तरपालकः धर्मसेतुर्लोकधृतिः सुधामान्तरपालकः सुचे सुधर्मान्तरपालकः તમારામાં શું છે સુધામાંતર સુધર્મ જોવું પડશે उपहर्ता योगपतिर्बृहद्भानुः क्रियापतिः उपहर्ता योगपतिर्बृहद्भानुः क्रियापतिः चतुर्दश प्रमाणात्मा धर्मो मन्वादिबोधकः चतुर्दश प्रमाणात्मा धर्मो मन्वादिबोधकः लक्ष्मीभोगैकनिलयो देवमन्त्रप्रदायकः लक्ष्मीभोगैकनिलयो देवमन्त्रप्रदायकः दैत्यव्यामोहकः साक्षात् गरुडस्कन्दसंश्रयः दैत्यव्यामोहकः साक्षात् गरुडस्कन्दसंश्रयः लीलामन्दरधारी च दैत्यवासुकिपूजितः लीलामन्दरधारी च दैत्यवासुकिपूजितः समुद्रोन्मथनायत्तो विघ्नकर्ता स्ववाक्यकृत समुद्रोन्मथनायत्तो विघ्नकर्ता स्ववाक्यकृत आदिकूर्मः पवित्रात्मा मन्दराघर्षणोत्सुकः आदिकूर्मः पवित्रात्मा मन्दराघर्षणोत्सुकः श्वासैजदब्धिवार्वीचिः कल्पान्तावधिकार्यकृत कल्पान्तावधिकार्यकृत चतुर्दश महारत्नो लक्ष्मी सौभाग्यवर्धनः चतुर्दश महारत्नो लक्ष्मी सौभाग्यवर्धनः धन्वन्तरिः सुधाहस्तो यज्ञभोक्तार्तिनाशनः धन्वन्तरिः सुधाहस्तो यज्ञभोक्तार्तिनाशनः आयुर्वेदप्रणेता च देवदैत्याखिलार्चितः आयुर्वेद
बुद्धिव्यामोहको देव कार्यसाधनतत्परः बुद्धिव्यामोहको देव कार्यसाधनतत्परः स्त्रीरूपो मायया वक्ता दैत्यान्तःकरणप्रियः श्रीरूपो मायया वक्ता दैत्यान्तःकरणप्रियः पायितामृतदेवांशो युद्धहेतुस्मृतिप्रदः मायितामृतदेवांशो युद्धहेतुस्मृतिप्रदः सुमालिमालिभदकृन्माल्यवत्प्राणहारकः मालिमालिवत्कृन्माल्यवत्प्राणहारकः कालनेमि शिरश्छेदी दैत्ययज्ञविनाशकः कालनेमिशिरच्छेदी दैत्ययज्ञविनाशकः इन्द्रसामर्थ्यदाता च दैत्यशेषस्थितिप्रियः इन्द्रसामर्थ्यदाता च दैत्यशेषस्थितिप्रियः शिवव्यामोहको मायी भृगुमन्त्रस्वशक्तिदः शिवव्यामोहको मायी मृगुमन्त्रस्वशक्तिदः बलिजीवनकर्ता च स्वर्गहेतुर्व्रतार्चितः बलिजीवनकर्ता च स्वर्गहेतुव्रतार्चितः आदित्यानन्दकर्ता च कश्यपादिति सम्भवः आदित्यानन्दकर्ता च कश्यपादिसम्भवः उपेन्द्र इन्द्रावरजो वामनो ब्रह्मरूपधृक उपेन्द्र इन्द्रावरजो वामनो ब्रह्मरूपधृक ब्रह्मादिसेवितवपुर्यज्ञपावनतत्परः ब्रह्मादिसेवितवपुर्यज्ञपावनतत्परः याञ्चोपदेशकर्ता च ज्ञापिता शेषसंस्थितिः याञ्चोपदेशकर्ता च ज्ञापिता शेषसंस्थितिः सत्यार्थप्रेरकः सर्वहर्ता गर्वविनाशकः सत्यार्थप्रेरकः सर्वहर्ता गर्वविनाशकः त्रिविक्रमस्त्रिलोकात्मा विश्वमूर्तिः पृथुश्रवाः त्रिविक्रमस्त्रिलोकात्मा विश्वमूर्तिः पृथुश्रवाः पाशबद्धबलिः सर्वदैत्यपक्षोपमर्दकः पाशबद्धबलिः सर्वदैत्यपक्षोपकन्दकः सुतलस्थापितबलिः स्वर्गाधिकसुखप्रदः सुतलस्थापितबलिः स्वर्गाधिकसुखप्रदः कर्मसम्पूर्तिकर्ता च स्वर्गसंस्थापितामरः कर्मसम्पूर्तिकर्ता च स्वर्गसंस्थापितामरः ज्ञातत्रिविधधर्मात्मा महामीनोऽब्धिसंश्रयः ज्ञातत्रिविधधर्मात्मा महामीनोऽब्धिसंश्रयः सत्यव्रतप्रियो गोप्तामत्स्यमूर्तिरधृतः सत्यव्रतप्रियो गोप्तामत्स्यमूर्तिधृतश्रुतिः सत्यव्रतप्रियो गोप्ता मत्स्यमूर्तिर्धृतश्रुतिः शृङ्गबद्धधृतक्षोणिः सर्वार्थज्ञापको गुरुः शृङ्गबद्धधृतक्षोणिः सर्वार्थज्ञापको गुरुः ईशसेवकलीलात्मा सूर्यवंशप्रवर्तकः ईशसेवकलीलात्मा सूर्यवंशप्रवर्तकः सोमवंशोद्भवकरो मनुपुत्रगतिप्रदः सोमवंशोद्भवकरो मनुपुत्रगतिप्रदः अम्बरीषप्रियः साधुर्दुर्वासा गर्वनाशकः अम्बरीषप्रियः साधु दुर्वासा गर्वनाशकः ब्रह्मशापोपसंहर्ता भक्तकीर्तिविवर्धनः ब्रह्मशापोपसंहर्ता भक्तकीर्तिविवर्धनः इक्ष्वाकुवंशजनकः सगराद्यखिलार्थदः इक्ष्वाकुवंशजनकः सगराद्यखिलार्थदः भगीरथमहायत्नो गङ्गाधौताङ्घ्रि भगीरथमहायत्नो गङ्गाधौताङ्घ्रिपङ्कजः भगीरथमहायत्नो गङ्गाधौताङ्घ्रिपङ्कजः ब्रह्मस्वामी शिवस्वामी सगरात्मजमुक्तिदः ब्रह्मस्वामी शिवस्वामी सगरात्मजमुक्तिदः खट्वाङ्गमोक्षहेतुश्च रघुवंशविवर्धनः खट्वाङ्गमोक्षहेतुश्च रघुवंशविवर्धनः
रघुनाथो रामचन्द्रो रामभद्रो रघुप्रियः रघुनाथो रामचन्द्रो रामभद्रो रघुप्रियः अनन्तकीर्तिः पुण्यात्मा पुण्यश्लोकैकभास्करः अनन्तकीर्तिः पुण्यात्मा पुण्यश्लोकैकभास्करः कोशलेन्द्रः प्रमाणात्मा सेव्यो दशरथात्मजः कौशलेन्द्रप्रमाणात्मा सेव्यो दशरथात्मजः लक्ष्मणो भरतश्चैव शत्रुघ्नो व्यूहविग्रहः लक्ष्मणो भरतश्चैव शत्रुघ्नो व्यूहविग्रहः विश्वामित्रप्रियो दान्तस्ताटकावधमोक्षदः विश्वामित्रप्रियो दान्तस्ताटकावधमोक्षदः वायव्यास्त्रावनिक्षिप्तमारीचश्च सुबाहुः वायव्यास्त्रदनिक्षिप्तमारीश्च सुबाहुः वृषध्वजधनुर्भङ्गप्राप्त सीतामहोत्सवः वृषध्वजधनुर्भङ्गप्राप्त सीता महोत्सवः सीतापतिर्भृगुपतिर्गर्वपर्वतनाशकः सीतापतिर्भृगुपतिर्गर्वपर्वतनाशकः भृगुपतिर् भृगुपति से भृगुपति अच्छा ठीक है अयोध्यास्त महाभोगयुक्त लक्ष्मी विनोदवान् अयोध्यास्त महाभोगयुक्त लक्ष्मी विनोदवान् कैकेयी वाक्यकर्ता च पितृवाक् परिपालकः कैकेयी वाक्यकर्ता च पितृवाक्य परिपालकः वैराग्यबोधको नन्यसात्विकस्थानबोधकः वैराग्यबोधको नन्यसात्विकस्थानबोधकः अहल्या दुःखहारी च गुहस्वामी स लक्ष्मणः अहल्या दुःखहारी च गुहस्वामी स लक्ष्मणः चित्रकूटप्रियस्थानो दण्डकारण्यपावनः चित्रकूटप्रियस्थानो दण्डकारण्यपावनः शरभङ्गसुतीक्ष्णादिपूजितो गस्त्यभाग्यभूः शरभङ्गसुतीक्ष्णादिपूजितो कस्य भाग्यभूः ऋषिसम्प्रार्थितकृतेर्विराधवधपण्डितः ऋषिसम्प्रार्थितकृतिविराधवधपण्डितः छिन्नशूर्पणखानासः खरदूषणघातकः छिन्नशूर्पणखानासः खरदूषणघातकः एकबाणहतानेकसहस्रबलराक्षसः एकबाणहतानेकसहस्रबलराक्षसः मारीचघाते नियतसीतासम्बन्धशोभनः मारीचघाती नियतसीतासम्बन्धशोभनः सीतावियोगव्यग्रश्च जटायुवधमोक्षदः सीतावियोगनाट्यश्च जटायुधमोक्षदः શું છે सीतावियोग सीतावियोग व्यग्रश्च अच्छा शबरीपूजितो भक्त हनुमत्प्रमुखावृतः शबरी पूजितो भक्त हनुमत् थोड़ा वॉल्यूम मारो दुन्दुभ्यस्थिप्रहरणस्तप्ततालविभेदनः दुन्दुभ्यस्ति प्रहरणः सप्ततालविभेदनः सुग्रीवराज्यदोवालिघाती सागरशोषणः सुग्रीवराज्यतो वालीघाती सागरशोषणः सेतुबन्धनकर्ता च विभीषणहितप्रदः सेतुबन्धनकर्ता च विभीषणहितप्रदः रावणादिशरश्छेदी राक्षसाघौघनाशकः रावणादिशरश्छेदी राक्षसाघौघनाशकः सीताभयप्रदाता च पुष्पकागमनोत्सुकः सीताभयप्रदाता च पुष्पकागमनोत्सुकः अयोध्यापतिरत्यन्तसर्वलोकसुखप्रदः अयोध्यापतिरत्यन्त सर्वलोकसुखप्रदः मथुरापुरनिर्माता सकृतज्ञस्वरूपदः मथुरापुरनिर्माता सुकृतस्नस्वरूपः
पदः जनकज्ञानगम्यश्च ऐलान्तः प्रकटश्रुतिः जनकज्ञानगम्यश्च ऐलान्तप्रकटश्रुतिः हैहयान्तकरो रामो दुष्टक्षत्रविनाशकः हैहयान्तकरो रामो दुष्टक्षत्रविनाशकः सोमवंशहितैकात्मा यदुवंशविवर्धनः सोमवंशहितैकात्मा यदुवंशविवर्धनः परब्रह्मावतरणः केशवः क्लेशनाशनः परब्रह्मावतरणः केशवः केशनाशनः भूमिभारावतरणो भक्तार्थाखिलमानसः भूमिभारावतरणो भक्तार्थाखिलमानसः सर्वभक्तनिरोधात्मा लीलानन्तनिरोधकृत सर्वभक्तनिरोधात्मा लीलानन्तनिरोधकृत भूमिष्ठपरमानन्दो देवकीशुद्धिकारणम् भूमिष्ठपरानन्दो देवकी शुद्धिकारणम् वसुदेवज्ञाननिष्ठसमजीवनिवारकः वसुदेवज्ञाननिष्ठसमजीवनिवारकः सर्ववैराग्यकर्णस्वलीलाधारसाधकः सर्ववैराग्यकरणस्वलीलाधारशोधकः शोधकः मायाज्ञापनकर्ता च शेषसंभारसंभृतिः मायाज्ञापनकर्ता च शेषसंभारसंवृतिः भक्तक्लेशपरिज्ञाता तन्निवारणतत्परः भक्तक्लेशपरिज्ञाता तन्निवारणतत्परः आविष्टवसुदेवांशो देवकी गर्भभूषणम् आविष्टवसुदेवांशो देवकी गर्भभूषणम् पूर्णतेजोमयः पूर्णस्कंसादृश्यप्रतापवान् पूर्णतेजोमयः पूर्णकंसादृश्यप्रतापवान् विवेकज्ञानदाता च ब्रह्माद्यखिलसंस्तुतः विवेकज्ञानदाता च ब्रह्माद्यखिलसंस्तुतः सत्यो जगत्कल्पतरुर्नानारूपविमोहनः सत्यो जगत्कल्पतरुर्नानारूपविमोहनः भक्तिमार्गप्रतिष्ठाता विद्वन्मोहप्रवर्तकः भक्तिमार्गप्रतिष्ठाता विद्वन्मोहप्रवर्तकः मूलकालगुणद्रष्टा नयनानन्दभाजनम् मूलकालगुणद्रष्टा नयनानन्दभाजनम् वसुदेवसुखाब्दिश्च देवकी नयनामृतम् वसुदेवसुखाब्दिश्च देवकी नयनामृतम् पितृमातृसुतः पूर्वसर्ववृत्तान्तबोधकः पितृमातृस्तुतः पूर्वसर्ववृत्तान्तबोधकः गोकुलागतलीलाप्तवसुदेवकरस्थितिः गोकुलागतिलीलाप्तवसुदेवकरस्थितिः सर्वेशत्वप्रकटनो मायाव्यत्ययकारकः सर्वेश्वत्वप्रकटनो मायाव्यत्ययकारकः ज्ञानमोहितदुष्टेशः प्रपञ्चास्मृतिकारणम् ज्ञानमोहितदुष्टेश प्रपञ्चास्मृतिकारणम् यशोदानन्दनो नन्दभाग्यभूगोकुलोत्सवः यशोदानन्दनो नन्दभाग्यभूकोत्सवः नन्दप्रियो नन्दसूनुर्यशोदायास्तनन्दयः नन्दप्रियो नन्दसूनुर्यशोदायास्तनन्दयः पूतनासुपयः पाता मुग्धभावातिसुन्दरः पूतनासुपयः पाता मुग्धभावातिसुन्दरः सुन्दरी हृदयानन्दो गोपीमन्त्राभिमन्त्रितः सुन्दरी हृदयानन्दो गोपीमन्त्राभिमन्त्रितः गोपालाश्चर्यरसकृत्शकटासुरखण्डनः गोपालाश्चर्यरसकृत्सकटासुरखण्डनः नन्दव्रजजनानन्दी नन्दभाग्यमहोदयः नन्दव्रजजनानन्दी नन्दभाग्यमहोदयः तृणावर्तवदोत्साहो यशोदाज्ञानविग्रहः तृणावर्तवदोत्साहो
बलभद्र प्रियः कृष्णः संकर्षण सहायवान् बलभद्रप्रियः कृष्ण संकर्षण सहायवान् रामानुजो वासुदेवो गोष्ठाङ्गणगति प्रियः रामानुजो वासुदेवो गोष्ठाङ्गणगतिप्रियः किङ्किणीरवभावज्ञो वत्सपुच्छावलम्बनः किङ्किणीरवभावज्ञो वत्सपुच्छावलम्बनः नवनीतप्रियो गोपी मोहसंसारनाशकः नवनीतप्रियो गोपी मोहसंसारनाशकः गोपबालकभावज्ञश्चौर्यविद्याविशारदः गोपबालकभावज्ञश्च चौर्यविद्याविशारदः मृत्सनाभक्षणनिलाश्च माहात्म्यज्ञानदायकः कृत्स्नाभक्षणलीलास्य माहात्म्यज्ञानदायकः धराद्रोणप्रीतिकर्ता दधिभाण्डविभेदनः राद्रोणप्रीतिकर्ता दधिभाण्डविभेदनः दामोदरो भक्तवश्यो यमलार्जुनभञ्जनः दामोदरो भक्तवश्यो यमलार्जुनभञ्जनः बृहद्वनमहाश्चर्यो वृन्दावनगतिप्रियः बृहद्वनमहाश्चर्यो वृन्दावनगतिप्रियः वत्सघाती बालकेलिर्बकासुरविषूदनः वत्सगाती बालकेलिर्बकासुरनिषूदनः अरण्यभोक्ताप्यथवा बाललीलापरायणः अरण्यभोक्ताप्यथवा बाललीलापरायणः प्रोत्साहजनकश्चैव मघासुरनिषूदनः प्रोत्साहजनकश्चैव मघासुरनिषूदनः व्यालमोक्षप्रदः पुष्टो ब्रह्ममोहप्रवर्धनः व्यालमोक्षप्रदः पुष्टो ब्रह्ममोहप्रवर्धनः अनन्तमूर्तिः सर्वात्मा जङ्गमस्थावराकृतिः अनन्तमूर्तिः सर्वात्मा जङ्गमस्थावराकृतिः ब्रह्ममोहनकर्ता च स्तुत्य आत्मा सदा प्रियः ब्रह्ममोहनकर्ता च स्तुत्य आत्मा सदा प्रियः गोचारणपरायणः लीलाविरतिर्गोचारण परायणः वृन्दावनलता गुल्मवृक्षरूपनिरूपकः वृन्दावनलता गुल्मवृक्षरूपनिरूपकः नादब्रह्मप्रकटनो वयःप्रतिकृतिस्वनः नादब्रह्मप्रकटनो वयः प्रतिकृतिस्वनः बहिर्नृत्यानुकरण गोपालानुकृतिस्वनः बहिर्नृत्यानुकरणो गोपालानुकृतिस्वनः सदाचारप्रतिष्ठाता बलश्रमनिराकृतिः सदाचारप्रतिष्ठाता बलश्रमनिराकृतिः तरुमूलकृताशेषतल्पशायी सखिस्तुतः तरुमूलकृताशेषतल्पशायी सखिस्तुतः गोपालसेवितपदश्रीलालितपदाम्बुजः गोपालसेवितप्रदश्रीलालितपदाम्बुजः गोपसम्प्रार्थितफलादाननाश्रितधेनुकः गोपसम्प्रार्थितफलदाननाशितधेनुकः कालीयफणिमाणिक्यरञ्जितश्रीपदाम्बुजः कालीयफणिमाणिक्यरञ्जितश्रीपदाम्बुजः दृष्टिसञ्जीविता गोपिका दृष्टिसञ्जीविता गोपिका प्रियः लीलासम्पीतदावाग्निः प्रलम्बवधपण्डितः लीलासम्पीतदावाग्निः प्रलम्बवदपण्डितः धावाज्ञावृतगोपालदृष्ट्याच्छादनवन्निपः दावाज्ञहृतगोपालदृष्ट्याच्छादनवन्निपः वर्षाशरद्विभेतिः श्रीर्गोपिकामप्रबोधकः वर्षा शरद्विभूतिः श्रीगोपिकामप्रबोधकः विभूति से हाँ।
વર્ષા શરદ વિભેતિ વિભૂતિ એવું હોવું જોઈએ આમ તો. गोपीरत्नस्तुताशेष वेणुवाद्य विशारदः गोपीरत्नस्तुता शेष वेणुवाद्य विशारदः कात्यायनि व्रतव्याज सर्वभावाश्रिताङ्गनः कात्यायनि व्रतव्याज सर्वभावाश्रिताङ्गनः सत्सङ्गतिस्तुतिव्याजस्तुतवृन्दावनाङ्घ्रिपः सत्सङ्गतिस्तुतिव्याजस्तुतवृन्दावनाङ्गतिपः गोपक्षुच्छान्ति संव्याज विप्रभार्या प्रसादकृत गोपशुक्षान्ति संव्याज विप्रभार्या प्रसादकृत हेतुप्राप्तेन्द्रयागस्वकार्यगोसवबोधकः हेतुप्राप्तेन्द्रयागस्वकार्यगोसवबोधकः शैलरूपकृताशेषरसभोगसुखावहः शैलरूपकृताशेषरसभोगसुखावहः लीला गोवर्धनोद्धारपालितस्वव्रजप्रियः लीला गोवर्धनोद्धारपालितस्वव्रजप्रियः गोपस्वच्छन्दलीलार्थगर्गवाक्यार्थबोधकः गोपस्वच्छन्दलीलार्थगर्गवाक्यार्थबोधकः इन्द्रधेनुस्तुतिप्राप्तगोविन्देन्द्राभिधावन गोविन्देन्द्राभिधानवान् इन्द्रधेनुस्तुतिप्राप्तगोविन्देन्द्राभिधानवान् व्रतादिधर्मसंसक्तनन्दक्लेशविनाशकः व्रतादिधर्मसंसक्तनन्दक्लेशविनाशकः नन्दादिगोपमात्रेष्ठवैकुण्ठगतिदायकः नन्दादिगोपमात्रेष्टवैकुण्ठगतिदायकः वेणुवादस्मरक्षोभमत्तगोपिविमुक्तिदः वेणुवादस्मरक्षोभमत्तगोपीमुक्तिदः सर्वभावप्राप्तगोपी सुखसंवर्धनक्षमः सर्वभावप्राप्तगोपी सुखसंवर्धनक्षमः गोपी गर्वप्रणाशार्थतिरोधानसुखप्रदः गोपी गर्वप्रणाशार्थतिरोधानसुखप्रदः એ તો તિરોધાન સુખપ્રદ હે. એ તો ગોપીઓના ગર્વનો નાશ કરવાનો અંતર્ધાન થઈ ગયા સુખપ્રદ હે ભાઈ. તિરોધાન સુખપ્રદ અંતર્ધાન પણાનું સુખ. એ તો બીજા રડારોળ કરતી રહી. कृष्ण भाव व्याप्त विश्व गोपी भावित वेशधृक कृष्ण भाव व्याप्त विश्व गोपी भावित वेशधृक राधा विशेष संभोग प्राप्त दोष निवारक राधा विशेष संभोग प्राप्त दोष निवारकः परम प्रीति संगीत सर्वाद्भुत महागुण परम प्रीति संगीत सर्वाद्भुत महागुणः मानापनोदनाक्रंद गोपी दृष्टि महोत्सव मानापनोदनाक्रन्द गोपी दृष्टि महोत्सवः गोपिका व्याप्त सर्वांग स्त्री संभाषा विदार विशारदः गोपिका व्याप्त सर्वांग स्त्री संभाषा विशारदः रासोत्सव महासौख्य गोपी संभोग सागरः रासोत्सव महासौख्य गोपी संभोग सागरः जलस्थलरति व्याप्त गोपी दृष्ट्या विपूजितः जलस्थलरति व्याप्त गोपी दृष्ट्या विपूजितः शास्त्रानपेक्ष कामैक मुक्तिद्वार विवर्धनः शास्त्रानपैक्षकामैकमुक्तिद्वार विवर्धनः सुदर्शन महासर्पग्रस्त नंद विमोचकः सुदर्शन महासर्पग्रस्त नंद विमोचकः गीत मोहितर
ગોપી ભાઈ રેફ છે. ગીત મોહિત ગોપી ધૃક શંખચૂડ વિનાશક. गीतमोहित गोपी दृक् शङ्खचूड विनाशकः. गुणसंगीत संतुष्टिर्गोपी संसार विस्मृतिः. गुणसङ्गीत सन्तुष्टि गोपी संसार विस्मृतिः. अरिष्टमथनो दैत्य बुद्धिव्यामोहकारकः. अरिष्टमतनो दैत्य बुद्धिव्यामोहकारकः. केशिघाती नारदेष्टो व्योमासुरविनाशकः. केशिघाती नारदेष्टो व्योमासुरविनाशकः. अक्रूरभक्तिसम्राद्ध पादरेणुमहानिधिः. अक्रूरभक्तिसम्राद्धपादरेणुमहानिधिः. रथावरोह शुद्धात्मा गोपीमानसहारकः. रथावरोह शुद्धात्मा गोपीमानसहारकः. हृदसन्दर्शिता शेषवैकुण्ठाक्रूरसंस्तुतः. हृदसन्दर्शिता शेषवैकुण्ठक्रूरसंस्तुतः. मथुरागमनोत्साहो मथुराभाग्यभाजनम्. मथुरागमनोत्साहो मथुराभाग्यभाजनम्. मथुरानगरी शोभा दर्शनोत्सुकमानसः. मथुरानगरी शोभा दर्शनोत्सुकमानसः. दुष्टरञ्जकघाती च वायकार्चितविग्रहः. दुष्टरञ्जकघाती च वायकार्चितविग्रहः. वस्त्रमाला सुशोभाङ्गः कुब्जालेपनभूषितः. वस्त्रमाला शुशोभाङ्गकुब्जालेपनभूषितः. कुब्जा स्वरूपकर्ता च कुब्जारतिवरप्रदः. कुब्जास्वरूपकर्ता च कुब्जारतिवरप्रदः. प्रसादरूपसन्तुष्टो हरकोदण्डखण्डनः. प्रसादरूपसन्तुष्ट हरकोदण्डखण्डनः. संतुष्टो છે કે સંતુષ્ટા છે? એ બાજુ शकलाहत कंसाप्त धनुरक्षक सैनिकः. शकलाहत कंसाप्त धनुरक्षक सैनिकः. जाग्रस्वप्न भयव्याप्त मृत्युलक्षण बोधकः. जाग्रत्स्वप्न भयव्याप्त मृत्युलक्षण बोधकः. मथुरा मल्ल ओजस्वी मल्लयुद्ध विशारदः. मथुरा मल्ल ओजस्वी मल्लयुद्ध विशारदः. सद्यः कुवलया पीडघाती चाणूरमर्दनः. सद्यः कुवलया पीडघाती चाणूरमर्दनः. लीलाहत महामल्लः शलतोषलघातकः. लीलाहत महामल्लः शलतोषलघातकः. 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 कंसान्तको जितामित्रो वसुदेवविमोचकः. कंसान्तको जितामित्रो वसुदेवविमोचकः. ज्ञाततत्त्वपितृज्ञानमोहनामृतवाङ्मयः. ज्ञाततत्त्वपितृज्ञानमोहनामृतवाङ्मयः. उग्रसेनप्रतिष्ठाता यादवाधिविनाशकः. उग्रसेन प्रतिष्ठाता यादवादिविनाशकः. नन्दादिसान्त्वनकरो ब्रह्मचर्यव्रते स्थितः. नन्दादिसान्त्वनकरो ब्रह्मचर्यव्रते स्थितः. गुरुशुश्रूणपरो विद्यापारमितेश्वरः. गुरुशुश्रूषणपरो विद्यापारमितेश्वरः. सान्दीपनिमृतापत्यदाता कालान्तकादिजित्. सान्दीपनिमृतापत्यदाता कालान्तकादिजित्. गोकुलाश्वासनपरो यशोदानन्दपोषकः. गोकुलाश्वासनपरो यशोदानन्दपोषकः. गोपिका विरहव्याजमनोगतिरतिप्रदः. गोपिका विरहव्याजमनोगतिरतिप्रदः.
समोद्भव भ्रमरवाग् गोपिका मोहनाशकः समोद्धव भ्रमरवात् गोपिका मोहनाशकः कुब्जारतिप्रदो क्रूरपवित्रीकृतभूगृहः उपचारतिप्रदो क्रूरपवित्रीकृतभूगृहः वृथा दुःखप्रणेता च पाण्डवानां सुखप्रदः कृता दुःखप्रणीता च पाण्डवानां सुखप्रदः जरासन्धसमानीतसैन्यघातविचारकः जरासन्धसमानीतसैन्यघाती विचारकः घाती છે કે ઘાત છે? પછી બે જુદા શબ્દો છે? એ ખરું, વિચારક જુદો છે. જુદા ઘાતી હોય તો બે જુદા શબ્દ હોવા જોઈએ, અહીંયા તો એક જ છે. યવન વ્યાપ્ત મથુરાજન દત્તકુશસ્થલિ દ્વારકાદ્ભુત નિર્માણ વિસ્માયત સુરાસુરઃ મનુષ્ય માત્ર ભોગાર્થ ભૂમ્યા નીતેન્દ્ર વૈભવઃ યવન વ્યાપ્ત મથુરા નિર્ગમાનંદ વિગ્રહઃ મુચુકુંદ મહાબોધ યવન પ્રાણદર્પઃ મુચુકુંદ સ્તુતાશેષ ગુણકર્મ મહોદયઃ ફલપ્રદાન સંતુષ્ટિર્જન્માંતરિત મોક્ષદઃ शिव ब्राह्मण वाक्याप्त जय भीत विभावनः प्रवर्षण प्रार्थिताग्निदान पुण्य महोत्सवः रुक्मिणी रमणः कामपिता प्रद्युम्न भावनः स्यमन्तकमणिव्याज प्राप्त जाम्बवती पतिः सत्यभामा प्राणपतिः कालिन्दीरतिवर्धनः मित्रविन्दापतिः सत्यापतिर्वृषनिषूदनः भद्रावाञ्छितभर्ता च लक्ष्मणावर्णक्षमः इन्द्रादिप्रार्थितवदनरकासुरसूदनः मुरारिः पीठहन्ता च ताम्रादिप्राणहारकः षोडशस्त्रीसहस्रेशच्छत्रकुण्डलदानकृत पारिजातापहरणो देवेन्द्रमदनाशकः रुक्मिणी समवसर्वस्त्री साध्यभोगरतिप्रदः रुक्मिणी परिहासोक्तिवाक्तिरोधानकारकः पुत्रपौत्र महाभाग्य गृहधर्म प्रदर्शकः शंबरांतक सत्पुत्र विवाहत रुक्मिकः उषापहृत पौत्र श्रीर्बाणबाहु निवारकः
शीतज्वरभयव्याप्तज्वरसंस्तुतषड्गुणः शीतज्वरभयव्याप्तज्वरसंस्तुतषड्गुणः शङ्करप्रतियोद्धा च द्वन्द्वयुद्धविशारदः शङ्करप्रतियोद्धा च द्वन्द्वयुद्धविशारदः नृगपापप्रभेत्ता च ब्रह्मस्वगुणदोषदृक् मृगपापप्रभेत्ता च ब्रह्मस्वगुणदोषदृक् विष्णुभक्तिविरोधैकब्रह्मस्वविनिवारकः विष्णुभक्तिविरोधैकब्रह्मस्वविनिवारकः बलभद्राहितगुणो गोकुलप्रीतिदायकः बलभद्राहितगुणो गोकुलप्रीतिदायकः गोपीस्नेहैकनिलयो गोपीप्राणस्थितिप्रदः गोपीस्नेहैकनिलयो गोपीप्राणस्थितिप्रदः वाक्यातिगामि यमुना हलार्कर्षणवैभवः वाक्यातिगामी यमुना हलाकर्षण वैभवः पौण्ड्रकत्याजितस्पर्धः काशीराजविभेदनः पौण्ड्रकत्याजितस्पर्धकाशिराजविभेदनः काशीनिदाहकर्णः शिवभस्मप्रदायकः काशीनिदाहकर्णः शिवभस्मप्रदायकः द्विविधप्राणघाती च कौरवाखर्वगर्वनुत विविधप्राणघाती च कौरवाखर्वगर्वनुत लाङ्गुलाकृष्टनगरी संविघ्नाखिलनागरः लाङ्गुलाकृष्णनगरी संविघ्नाखिलनागरः प्रपन्नाभयदः साम्ब प्राप्तसन्मानभाजनम् प्रपन्नाभयदः साम्ब प्राप्तसन्मानभाजनम् नारदान्विष्टचरणो भक्तिविक्षेपनाशकः नारदान्विष्टचरणो भक्तिविक्षेपनाशकः सदाचारैकनिलयः सुधर्माध्यासितासनः सदाचारैकनिलयः सुधर्माध्यासितासनः जरासन्धावरुद्धेन विज्ञापितनिजक्लमः जरासन्धावरुद्धेन विज्ञापितनिजक्लमः मन्त्रिद्धवादिवाक्योक्तप्रकारैकपरायणः मन्त्रिद्धवादिवाक्योक्तप्रकारैकपरायणः राजसूयादिमखकृत्सम्प्रार्थितसहायकृत राजसूयादिमखकृत्सम्प्रार्थितसहायकृत इन्द्रप्रस्थप्रयाणार्थमःसंभारसम्भृतिः इन्द्रप्रस्थप्रयाणार्थमहत्संभारसम्भृतिः जरासन्धवधव्याजमोचिता शेषभूमिपः जरासन्धवदव्याजमोचिता शेषभूमिपः सन्मार्गबोधको यज्ञशिक्षितावर्णतत्परः सन्मार्गबोधको यज्ञक्षितिवर्णतत्परः क्षितिवारणतत्परः શું છે વરણ शिशुपालहतिव्याजयशापविमोचकः शिशुपालहतिव्याजयशापविमोचकः दुर्योधनाभिमानाब्धिशोषबाणवृकोदरः दुर्योधनाभिनानाब्धिशुष्यमाणवृकोदरः मानाब्धि अच्छा महादेववरप्राप्तपुरुषाल्वविनाशकः महादेववरप्राप्तपुरुषाल्यविनाशकः शाल्वश शाल्यश हाँ दन्तवक्त्रवधव्याजविजया घौघनाशकः दन्तवक्त्रवदव्याजविजया घौघनाशकः विदूरथप्राणहर्ता न्यस्तशस्त्रास्त्रविग्रहः विदूरतप्राणहर्तान्यस्तशास्त्रस्त्रविग्रहः उपधर्मविलिप्ताङ्गसूतघाती वरप्रदः उपधर्मविलिप्ताङ्गसूतघाती वरप्रदः
बल्वल प्राणहरण पापा बल्व प्राणहरण पालितर्षि श्रुतिक्रियः बल्वल प्राणहरण पालितर्षि श्रुतिक्रियः सर्वतीर्थागनाशार्थ तीर्थयात्रा विशारदः सर्वतीर्थागनाशार्थ तीर्थयात्रा विशारदः ज्ञानक्रिया विभेदेष्ट फलसाधन तत्परः ज्ञानक्रिया विभेदेष्ट फलसाधन तत्परः सारथ्यादिक्रियाकर्ता भक्त्यवश्यत्वबोधकः सारथ्यादिक्रियाकर्ता भक्तवश्यत्वबोधकः सुदामरङ्कभार्यार्थभूम्या नीतेन्द्रवैभवः सुदामरङ्कभार्यार्थभूम्या नीतेन्द्रवैभवः रविग्रहनिमित्ताप्तकुरुक्षेत्रैकपावनः रविग्रहनिमित्ताप्तकुरुक्षेत्रैकपावनः नृपगोतसमस्तस्त्रीपावनार्थाखिलक्रियः नृपकोऽपि समस्तस्त्रीपावनार्थाखिलक्रियः गोप છે ગોપી છે गोपीजी ऋषिमार्ग प्रतिष्ठाता वसुदेवमखप्रियः ऋषिमार्ग प्रतिष्ठाता वसुदेवमखप्रियः वसुदेव ज्ञानदाता देवकी पुत्रदायकः वसुदेव ज्ञानदाता देवकी पुत्रदायकः अर्जुन स्त्री प्रदाता च बहुलाश्वस्वरूपदः अर्जुन स्त्री प्रदाता च बहुलाश्वस्वरूपदः श्रुतदेवेष्टदाता च सर्वश्रुतिनिरूपितः श्रुतदेवेष्टदाता च सर्वश्रुतिनिरूपितः महादेवाद्यतिश्रेष्ठो भक्तिलक्षणनिर्णयः महादेवाद्यतिश्रेष्ठो भक्तिलक्षणनिर्णयः मृकग्रस्तशिवत्राता नानावाक्यविशारदः कृपग्रस्तशिवत्राता नानावाक्यविशारदः नरगर्वविनाशार्थहृतब्राह्मणबालकः नरगर्वविनाशार्थहृतब्राह्मणबालकः लोकालोकपरस्थानस्थितबालकदायकः लोकालोकपरस्थानस्थितबालकदायकः द्वारकास्थमहाभोगनानास्त्रीरतिवर्धनः द्वारकास्थमहाभोगनानास्त्रीरतिवर्धनः मनस्तिरोधानकृतव्यस्तस्त्रीचित्तभावितः मनस्तिरोधानकृतव्यग्रस्त्रीचित्तभावितः मुक्तलीलाविहरणो मौसलव्याजसंहृतिः मुक्तिलीलाविहरणो मौसलव्याजसंहृतिः श्रीभागवतधर्मादिबोधको भक्तिनीतिकृत श्रीभागवतधर्मादिबोधको भक्तिनीतिकृत उद्धवज्ञानदाता च पञ्चविंशतिधा गुरुः उद्धवज्ञानदाता च पंचविंशतिथा गुरुः आचारमुक्तिभक्त्यादिवक्ता शब्दोद्भवस्थितिः आचारमुक्तिभक्त्यादिवक्ता शब्दोद्भवस्थितिः हंसो धर्मप्रवक्ता च सनकाद्युपदेशकृत हंसो धर्मप्रवक्ता च सनकाद्युपदेशकृत भक्तिसाधनवक्ता च योगसिद्धिप्रदायकः भक्तिसाधनवक्ता च योगसिद्धिप्रदायकः नानाविभूतिवक्ता च शुद्धधर्मावबोधकः नानाविभूतिवक्ता च शुद्धधर्मावबोधकः मार्गत्रयविभेदात्मा नानाशङ्कानिवारकः मार्गत्रयविभेदात्मा नानाशङ्कानिवारकः भिक्षुगीताप्रवक्ता च शुद्धसाङ्ख्यप्रवर्तकः भिक्षुगीता प्रवक्ता च शुद्धसाङ्ख्यप्रवर्तकः मनोगुणविशेषात्मा ज्ञापकोत्तमोपदेशकः
ज्ञापकोक्तपुरूरवाः मनोगुणविशेषात्मा ज्ञापकोक्तपुरूरवाः पूजाविधिप्रवक्ता च सर्वसिद्धान्तबोधकः पूजाविधिप्रवक्ता च सर्वसिद्धान्तबोधकः लघुस्वमार्गवक्ता च स्वस्थानगतिबोधकः लघुस्वमार्गवक्ता च स्वस्थानगतिबोधकः यादवाङ्गोपसंहर्ता सर्वाश्चर्यगतिक्रियः यादवाङ्गोपसंहर्ता सर्वाश्चर्यगतिक्रियः कालाधर्मभेदार्थवर्णनाशनतत्परः कालधर्मविभेदार्थवर्णानाशनतत्परः ये काल છે ને અહીંયા કાલા बुद्धो गुप्तार्थवक्ता च नानाशस्त्रविधायकः बुद्धो गुप्तार्थवक्ता च नानाशास्त्रविधायकः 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 नष्टधर्ममनुष्यादिलक्षणज्ञापनोत्सुकः नष्टकर्ममनुष्यादिलक्षणज्ञापनोत्सुकः आश्रयैकगतिज्ञाता कल्किः कलिमलापः आश्रयैकगतिज्ञाता कल्किः कलिमलापः शास्त्रवैराग्यसम्बोधो नानाप्रलयबोधकः शास्त्रवैराग्यसम्बोधो नानाप्रलयबोधकः विशेषतः शुकव्याजपरीक्षिज्ञानबोधकः विशेषतः शुकव्याजपरीक्षिज्ञानबोधकः शुकेष्टगतिरूपात्मा परीक्षिद्देहमोक्षदः सुखेष्टगतिरूपात्मा परीक्षिद्देहमोक्षदः शब्दरूपो नादरूपो वेदरूपो विभेदनः शब्दरूपो नादरूपो वेदरूपो विभेदनः व्यासः शाखाप्रवक्ता च पुराणार्थप्रवर्तकः व्यासशाखा प्रवक्ता च पुराणार्थप्रवर्तकः मार्कण्डेयप्रसन्नात्मा वटपत्रपुटेशयः मार्कण्डेयप्रसन्नात्मा वटपत्रपुटेशयः मायाव्याप्तमहामोहदुःखशान्तिप्रवर्तकः मायाव्याप्तमहामोहदुःखशान्तिप्रवर्तकः महादेवस्वरूपश्च भक्तिदाता कृपानिधिः महादेवस्वरूपश्च भक्तिदाता कृपानिधिः आदित्यान्तर्गतः कालो द्वादशात्मा सुपूजितः आदित्यान्तर्गतः कालो द्वादशात्मा सुपूजितः श्रीभागवतरूपश्च सर्वार्थफलदायकः श्रीभागवतरूपश्च सर्वार्थफलदायकः इतीदं कीर्तनीयस्य हरेर्नाम सहस्रकम् कीर्तनीयस्य हरेर्नाम सहस्रकम् पञ्चसप्ततिविस्तीर्णं पुराणान्तरभाषितम् पञ्चसप्ततिविस्तीर्णं पुराणान्तरभाषितम् य एतत्प्रातरुत्थाय श्रद्धावान् सुसमाहितः प्रातरुत्थाय श्रद्धावान् सुसमाहितः जपेदर्थाहितमतिः स गोविन्दपदं व्रजेत् जपेदर्थाहितमतिः स गोविन्दपदं व्रजेत् सर्वधर्मविनिर्मुक्तः सर्वसाधनवर्जितः सर्वधर्मविनिर्मुक्तः सर्वसाधनवर्जितः एतद्धारणमात्रेण कृष्णस्य पदवीं व्रजेत् एतद्धारणमात्रेण कृष्णस्य पदवीं व्रजेत् हर्यावेशितचित्तेन श्रीभागवतसागरात् हर्यावेशितचित्तेन श्रीभागवतसागरात् समुद्धृतानि नामानि चिन्तामणिनिभानिः समुद्धृतानि नामानि चिन्तामणिनिभानिः
कंठस्थितान्यर्थदीप्त्या बाधन्ते ज्ञानजं तमः कण्ठस्थितान्यर्थदीप्त्या बाधन्ते ज्ञानजं तमः भक्तिं श्रीकृष्णदेवस्य साधयन्ति विनिश्चितम् भक्तिं श्रीकृष्णदेवस्य साधयन्ति विनिश्चितम् किं बहुक्तेन भगवान् नामभिस्तुतषड्गुणः किं बहुक्तेन भगवान् नामभिस्तुतषड्गुणः आत्मभावं नयत्याशु भक्तिं च कुरुते दृढा आत्मभावं नयत्याशु भक्तिं च कुरुते दृढा यः कृष्णभक्तिमिह वाञ्छति साधनौघैः यः कृष्णभक्तिमिह वाञ्छति साधनौघैः नामानि भासुरयशांसि जपेत् स नित्यम् नामानि भासुरयशांसि जपेत् जपेत् स नित्यम् तं वै हरिस्वपुरुषं कुरुतेति शीघ्रम् तं वै हरिस्वपुरुषं कुरुतेति शीघ्रम् आत्मार्पणं समधिगच्छति भावतुष्टः आत्मार्पणं समधिगच्छति भावतुष्टः श्रीकृष्ण कृष्ण सकवृष्णिवृषावनिर्धृग श्रीकृष्ण कृष्ण शतवृष्णवृषभावनिर्दृग वृष्णिवृषावनिर्धृग वृषानिर्दृग વૃષ્ણિ વૃષવ વૃષાવગ્નિર્દૃક શું છે તમારામાં વૃષ્ણિ વૃષા વૃષભાવગ્નિ વૃષભાવગ્નિર્દૃગ વૃષભાવનિર્દૃગ એટલે વૃષ ભાવ છે વૃષ્ણિ વૃષાવનિર્ધૃક છે આમાં તો વૃષ્ણિ વૃષાવનિર્ધૃક તમારું શું છે વૃષ્ણિ વૃષભાવનિર્ધૃગ વૃષભાવ જોવું પડશે રાજન્ય વંશદહનાનપવર્ગ રાજન્યવંશ દહનાન એ ના એક છે કે બે છે રાજન્યવંશ દહનાનપવર્ગવી આછી છે રાજન્યવંશ દહનાનપવર્ગવીર્ય ગોવિંદ ગોપવનિતા વ્રજભૃત્ય ગીત तीर्थश्रवश्रवणमङ्गल पाहि भृत्यात् तीर्थश्रवश्रवणमङ्गल पाहि भृत्यात् इति श्रीभागवतसारसमुच्चये वैश्वानरोक्तपुरुषोत्तमनामसहस्रं सम्पूर्णम् એક નાનું સ્તોત્ર રહી ગયું છે હા ખબર નથી પણ આ તો બહુ અવાજ બહુ ઓછો થઈ ગયો આથી વધારે નથી આવતો એની વે શ્રી લક્ષ્મી અષ્ટોત્તર શતનામ સ્તોત્રમ મળ્યું બધાને ઓકે ચાલો સાથે જ કરીશું દેવ્યુવાચ દેવદેવ મહાદેવ ત્રિકાલજ્ઞ મહેશ્વર કરુણાકર દેવેશ ભક્તાનુગ્રહકારક અષ્ટોત્તરશતમ લક્ષ્મ્યા શ્રોતુમિચ્છામિ તત્વતઃ ईश्वर उवाच देवी साधु महाभागे महाभाग्यप्रदायकं
सर्वैश्वर्यकरं पुण्यं सर्वपापप्रणाशनं सर्वदारिद्र्यशमनं श्रवणाद्भुतिमुक्तिदं राजवश्यकरं दिव्यं गुह्याद्गुह्यतरं परं दुर्लभं सर्वदेवानां चतुष्षष्टिकलास्पदं पद्मादीनां वरान्तानां निधीनां नित्यदायकं समस्तदेव संसेव्यम् अणिमाद्यष्टसिद्धिदं किमत्र बहुनोक्तेन देवी प्रत्यक्षदायकं तव प्रीत्याद्य वक्ष्यामि समाहितमनः शृणु अष्टोत्तरशतास्यास्य महालक्ष्मीस्तु देवता क्लीं बीजपदमित्युक्तं शक्तिस्तु भुवनेश्वरी अङ्गन्यासः करन्नासस इत्यादिप्रतिकीर्तितः ध्यानं वन्दे पद्मकरां प्रसन्नवदनां सौभाग्यदां भाग्यदां हस्ताभ्यामभयप्रदां मणिगणैः नानाविधैर्भूषितां भक्ताभीष्टफलप्रदां हरिहर ब्रह्मादिभिः सेवितां पार्श्वे पङ्कजशङ्खपद्मनिधिभिः युक्तां सदा सरसिजनयने सरोजहस्ते धवलतरांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञ त्रिभुवनभूतिकरिप्रसीद मह्यम् ॐ प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां शुद्धां विभूतिं सुरभिं नमामि परमात्मिकां वाचं पद्मालयां पद्मां शुचिं स्वाहां सुधां सुधां धन्यां हिरण्मयीं लक्ष्मीं नित्यपुष्टां विभावरीम् अदितिं च दितिं दीप्ता वसुधां वसुधारिणीं नमामि कमलां कान्तां क्षमां क्षीरोदसम्भवाम् अनुग्रहपरां बुद्धिम् अनघां हरिवल्लभाम् अशोकामृतां दीप्तां लोकशोक आ બધું બીજી વિભક્તિમાં છે. ચાલો नमामि धर्मनिलयां करुणां लोकमातरं पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीं एक मिनट मारो बंद થઈ ગયો एक मिनट हाँ एक सेकंड भाई क्या છે પાછું क्या श्लोक में था पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालां धरां देवीं च पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखीं प्रभां नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपामिन्दिरामिन्दुशीतलाम् आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तां शुक्लमाल्याम्बरां श्रियं भास्करीं बिल्वनिलयां वरारोहां यशस्विनीं वसुन्धरामुदाराङ्गीं हरीं हेममालिनीं धनधान्यकरीं सिद्धिं सदा सौम्यां शुभप्रदां नृपवेश्मगतानन्दां वरलक्ष्मीं वसुप्रदां शुभां हिरण्यप्राकारां समुद्रतनयां जयां नमामि मङ्गलां देवीं विष्णुवक्षस्थलस्थितां विष्णुपत्नीं प्रसन्नाक्षीं नारायणसमाश्रितां दारिद्र्यध्वंसिनीं देवीं सर्वोपद्रववारिणीं नवदुर्गां महाकालीं ब्रह्मविष्णुशिवात्मिकां त्रिकालज्ञानसम्पन्नां नमामि भुवनेश्वरीं लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां
लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभव ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां मातर्नमामि कमले कमलायताक्षि श्रीविष्णुहृत्कमलवासिनि विश्वमातः क्षीरोदजे कमलकोमलगर्भगौरि लक्ष्मीप्रसीद सततं नमतां शरण्यै त्रिकालं यो जपेद्विद्वान् षण्मासं विजितेन्द्रियः दारिद्र्यध्वंसनं कृत्वा सर्वमाप्नोत्ययत्नतः देवी नाम सहस्रेषु पुण्यमष्टोत्तरं शतं येन श्रियमवाप्नोति कोटिजन्मदरिद्रतः भृगुवारे शतं धीमान् पठेद्वत्सरमात्रकम् अष्टैश्वर्यमवाप्नोतु कुबेर इव भूतले दारिद्र्यमोचनं नाम स्तोत्रमम्बा परं शतं येन श्रियमवाप्नोति कोटिजन्मदरिद्रतः भुक्त्वा तु विपुलान् भोगानस्या सायुज्यमाप्नुयात् प्रातःकाले पठेन्नित्यं सर्वदुःखोपशान्तये पठन् सुचिन्तयेद्देवीं सर्वाभरणभूषिताम् ॐ इति श्रीलक्ष्म्यष्टोत्तरशतनामस्तोत्र सम्पूर्णम्। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नमः। जन्माद्यस्य यतोऽन्वयातितरतश्चार्थेष्वभिज्ञस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। ॐ शान्ति शान्ति शान्तिः। हरि ओम। श्री गुरुभ्यो नमः। हरि ओम। આવું કરવું હોય તો આપણે 6 વાગે મળવું પડે. આપણે 2 કલાક થાય છે. હા સારું 6:30 પ્રિસાઇઝ 6:30. ચાલો કાલે એવું કરો. હા બરાબર.